अथातो भक्तिं व्याख्यास्यामः सात्वस्मिन् परमप्रेमरूपा अमृतस्वरूपा च यल्लब्ध्वा पुमान् सिद्धो भवति अमृतो भवति तृप्तो भवति यत्प्राप्य न किञ्चिद्वाञ्छति न शोचति न द्वेष्टि न रमते नोत्साही भवति यज्ञात्वा मत्तो भवति स्तब्धो भवति आत्मारामो भवति सा न कामयमाना निरोधरूपत्वात् निरोधस्तु लोकवेदव्यापारन्यासः तस्मिन्ननन्यता तद्विरोधिषूदासीनता च अन्याश्रयाणां त्यागोऽनन्यता लोकवेदेषु तदनुकूलाचरणं तद्विरोधिषूदासीनता भवतु निश्चयदार्ढ्यादूर्ध्वं शास्त्ररक्षणम् अन्यथा पातित्यशङ्कया लोकोऽपि तावदेव भोजनादिव्यापारस्त्वा शरीरधारणावधि तल्लक्षणानि वाच्यन्ते नानामतभेदात् पूजादिष्वनुराग इति पाराशर्यः कथादिष्विति गर्गः आत्मरत्यविरोधेनेति शाण्डिल्यः नारदस्तु तदर्पिताखिलाचारता तद्विस्मरणे परमव्याकुलतेति अस्त्येवमेवं यथा व्रजगोपिकानां न तत्रापि माहात्म्यज्ञानविस्मृत्यपवादः तद्विहीनं जाराणाम् इव नास्त्येव तस्मिंस्तत्सुखसुखित्वम् सा तु कर्मज्ञानयोगेभ्योऽप्यधिकतरा फलरूपत्वात् ईश्वरस्याप्यभिमानद्वेषित्वाद्दैन्यप्रियत्वात् तस्याज्ञानमेव साधनमित्येके अन्योन्याश्रयत्वमित्यन्ये स्वयं फलरूपतेति ब्रह्मकुमारः राजगृहभोजनादिषु तथैव दृष्टत्वात् न तेन राजपरितोषः क्षुच्छान्तिर्वा तस्मात् सैव परिग्राह्या मुमुक्षुभिः तस्याः साधनानि गायन्त्याचार्याः तत्तु विषयत्यागात् संगत्यागाच्च अव्यावृत्तभजनात् लोकेऽपि भगवद्गुणश्रवणकीर्तनात् मुख्यतस्तु महत्कृपयैव भगवत्कृपालेशाद्वा महत्सङ्गस्तु दुर्लभोगम्यो मोघश्च लभ्यतेऽपि तत्कृपयैव तस्मिंस्तज्जने भेदाभावात् तदेव साध्यताम् दुस्सङ्गः सर्वथैव त्याज्यः काम क्रोध मोह स्मृतिभ्रंश बुद्धिनाश सर्वनाशकारणत्वात् तरंगायिता अपीमे संगात् समुद्रायन्ति कस्तरति मायां यः संगांस्त्यजति यो महानुभावं सेवते यो निर्ममो भवति यो विविक्तस्थानं सेवते
यो लोकबन्धमुन्मूलयति निस्त्रैगुण्यो भवति यो योगक्षेमं त्यजति यः कर्मफलं त्यजति कर्माणि सन्न्यसति ततो निर्द्वन्द्वो भवति वेदानपि सन्न्यसति केवलम् अविच्छिन्नानुरागं लभते स तरति स लोकांस्तारयति अनिर्वचनीयं प्रेम स्वरूपम् मूकास्वादनवत् प्रकाशते क्वापि पात्रे गुणरहितं कामनारहितं प्रतिक्षणवर्धमानम् अविच्छिन्नं सूक्ष्मतरम् अनुभवस्वरूपम् तत्प्राप्य तदेवावलोकयति तदेव शृणोति तदेव भाषयति तदेव चिन्तयति गौणी त्रिधा गुणभेदाद् आर्तादिभेदाद्वा उत्तरस्मात् पूर्वपूर्वा श्रेयाय भवति अन्यस्मात् सौलभ्यं भक्तौ प्रमाणान्तरस्यानपेक्षत्वात् स्वयं प्रमाणत्वात् शान्तिरूपात् परमानन्दरूपात् च लोकहानौ चिन्तानकार्या निवेदितात्मलोकवेदत्वात् न तदसिद्धौ लोकव्यवहारो हेयः किन्तु फलत्यागस्तत्साधनं च कार्यमेव स्त्रीधननास्तिकचरित्रं न श्रवणीयम् अभिमानदम्भादिकं त्याज्यम् तदर्पिताखिलाचारः सन् कामक्रोधाभिमानादिकं तस्मिन्नेव करणीयम् त्रिरूपभङ्गपूर्वकं नित्यदास्य नित्यकान्ता भजनात्मकं प्रेमकार्यं प्रेमैव कार्यम् भक्ता एकान्तिनो मुख्याः कण्ठावरोधरोमाञ्चाश्रुभिः परस्परं लपमानाः पावयन्ति कुलानि पृथिवीं च तीर्थीकुर्वन्ति तीर्थानि सुकर्मीकुर्वन्ति कर्माणि सच्छास्त्रीकुर्वन्ति शास्त्राणि तन्मयाः मोदन्ते पितरो नृत्यन्ति देवताः सनाथा चेयं भूर्भवति नास्ति तेषु जातिविद्यारूपकुलधनक्रियादिभेदः यतस्तदीयाः वादो नावलम्ब्यः बाहुल्यावकाशत्वात् अनियतत्वाच्च भक्तिशास्त्राणि मननीयानि तदुद्बोधककर्माणि करणीयानि सुखदुःखेच्छालाभादित्यक्ते काले प्रतीक्ष्यमाणे क्षणार्धमपि व्यर्थं न नेयम् अहिंसा सत्यशौचदयास्तिक्यादिचरित्राणि पालनीयानि सर्वथा सर्वभावेन निश्चिन्तैर्भगवानेव भजनीयः संकीर्त्यमानः शीघ्रमेवाविर्भवति अनुभावयति भक्तान् त्रिसत्यस्य भक्तिरेव गरीयसी भक्तिरेव गरीयसी भक्तिरेव गरीयसी गुणमाहात्म्यासक्ति रूपासक्ति पूजासक्ति स्मरणासक्ति दास्यासक्ति सख्यासक्ति वात्सल्यासक्ति कान्त्यासक्ति आत्मनिवेदनासक्ति तन्मयासक्ति परमविरहासक्ति रूपैकधाप्येकादशधा भवति
इत्येवं वदन्ति जनजल्पनिर्भया एकमताः कुमारव्यासशुकशाण्डिल्य गर्गविष्णुकौण्डिन्य शेषोद्धवारुणिबलिहनुमद्विभीषणादयो भक्त्याचार्याः। य इह नारदप्रोक्तं शिवानुशासनं विश्वसिति श्रद्धत्ते स भक्तिमान् भवति स प्रेष्टं लभते प्रेष्टं लभत इति। अथातो भक्तिं व्याख्यास्यामः सा त्वस्मिन् परमप्रेमरूपा अमृतस्वरूपा च यल्लब्ध्वा पुमान् सिद्धो भवति अमृतो भवति तृप्तो भवति यत्प्राप्य न किञ्चित् वाञ्छति न शोचति न द्वेष्टि न रमते नोत्साहीर्भवति यज्ञात्वा मत्तो भवति स्तब्धो भवति आत्मारामो भवति सा न कामयमाना निरोधरूपत्वात् निरोधस्तु लोकवेदव्यापारन्यासः तस्मिन्ननन्यता तद्विरोधि शुदासीनता च अन्याश्रयाणां त्यागोऽनन्यता लोकवेदेषु तदनुकूलाचरणं तद्विरोधिषुदासीनता भवत् निश्चयदाध्यादूर्ध्वं शास्त्ररक्षणम् अन्यथा पातित्याशङ्कया लोकोऽपि तावदेव किन्तु भोजनादिव्यापारस्त्वा शरीरधारणावधि तल्लक्षणानि वाच्यन्ते नानामतभेदात् पूजादिष्वनुराग इति पाराशर्यः कथादिष्विति गर्गः आत्मरत्याविरोधे नेति शाण्डिल्यः नारदस्तु तदर्पिताखिलाचारता तद्स्मरणे परमव्याकुलतेति अस्त्येवमेवं यथा व्रजगोपिकानां तत्रापि न माहात्म्यज्ञानविस्मृत्यपवादः तद्विहीनं जाराणामिव नास्त्येव तस्मिंस्तत्सुखसुखित्वं सा तु कर्मज्ञानयोगेभ्योऽप्यधिकतरा फलरूपत्वात् ईश्वरस्याप्यभिमानद्वेषित्वात् दैन्यप्रियत्वाच्च तस्याः ज्ञानमेव साधनमित्येके अन्योन्याश्रयत्वमित्यन्ये स्वयं फलरूपतेति ब्रह्मकुमाराः राजगृहभोजनादिषु तथैव दृष्टत्वात् न तेन राजपरितोषक्षुद्धा शान्तिर्वा तस्मात् सैव ग्राह्या मुमुक्षुभिः तस्याः साधनानि गायन्त्याचार्याः तत्तु विषयत्यागात् सङ्गत्यागात् च अव्यावृतभजनात् लोकेऽपि भगवद्गुणश्रवणकीर्तनात् मुख्यतस्तु महत्कृपयैव भगवत्कृपालेशाध्वा महत्सङ्गस्तु दुर्लभो गम्यो मोघश्च लभ्यतेऽपि तत्कृपयैव तस्मिंस्तज्जते भेदाभावात् तदेव साध्यतां दुस्सङ्गः सर्वथैव त्याज्यः कामक्रोधमोहस्मृतिभ्रंशबुद्धिनाश सर्वनाशकारणत्वात् तरङ्गायिता अपि मे सङ्गात् समुद्रायन्ति कस्तरति मायां यः सङ्गं त्यजति यो महानुभावं सेवते निर्ममो भवति यो विविक्तस्थानं सेवते यो लोकबन्धमुन्मूलयति निस्त्रैगुण्यो भवति योगक्षेमं त्यजति यः कर्मफलं त्यजति कर्माणि संन्यस्यति ततो निर्द्वन्द्वो भवति
यो वेदानपि सन्न्यास्यति केवलमविच्छिन्नानुरागं लभते सतरति सतरति स लोकान् स्तारयति अनिर्वचनीयं प्रेमस्वरूपं मुखात् स्वादनवत् प्रकाशते क्वापि पात्रे गुणरहितं कामनारहितं प्रतिक्षणवर्धमानम् अविच्छिन्नं सूक्ष्मतरम् अनुभवरूपं तत्प्राप्य तदेवावलोकयति तदेव शृणोति तदेव भाषयति तदेव चिन्तयति गौणी त्रिधा गुणभेद आत्तादिभेदात्वा उत्तरस्मात् पूर्व श्रेयाय भवति अन्यस्मात् सौलभ्यं भक्तौ प्रमाणान्तरस्यानपेक्षत्वात् स्वयं प्रमाणत्वात् शान्तिरूपात् परमानन्दरूपात् च लोकहानौ चिन्तानकार्यानिवेदितात्मा लोकवेदशीलत्वात् न तत्सिद्ध्वौ लोकव्यवहारो ह्येयः किन्तु फलत्यागः तत्साधनं च कार्यमेव स्त्रीधननास्तिकवैरिचरित्रं न श्रवणीयम् अभिमानदम्भादिकं त्याज्यं तदर्पिताखिलाचारस्य कामक्रोधाभिमानादिकं तस्मिन्नेव करणीयं त्रिरूपभङ्गपूर्वकं नित्यदास नित्यकान्ता भजनात्मकं प्रेमकार्यं प्रेमैव कार्यं भक्ता एकान्तिनो मुख्याः कण्ठावरोधरो वाचाश्रुभिः परस्परं लपमानाः पावयन्ति कुलानि पृथिवीं च तीर्थीकुर्वन्ति तीर्थानि सुकर्मीकुर्वन्ति कर्माणि सच्छास्त्रीकुर्वन्ति शास्त्राणि तन्मयाः मोदन्ते पितरो नृत्यन्ति देवताः सनाथात् श्रेयं भूर्भवति नास्ति तेषु जातिविद्यारूपकुलधन क्रियाधिभेदः यतस्तदीयाः वादो नावलम्ब्य बाहुल्यावकाशत्वात् नियतत्वात् च भक्तिशास्त्राणि मननीयानि तदुद्बोधककर्माणि करणीयानि सुखदुःखे छायाभादित्यक्ते काले प्रतीक्ष्यमाणे क्षणार्धमपि व्यर्थं न नेयम् अहिंसा सत्यशौचदयास्तिख्यादि चारित्र्याणि परिपालनीयानि सर्वदा सर्वभावेन निश्चिन्तितैः भगवानेव भजनीयः सकीर्त्यमानः शीघ्रमेवाविर्भवति अनुभावयति च भक्तान् त्रिसत्यस्य भक्तिरेव गरीयसि गुणमाहात्म्या शक्तिरूपा शक्तिपूजा शक्तिस्मरणा शक्ति दास्या शक्ति सख्या शक्ति वात्सल्या शक्ति काष्ठा शक्त्यात्मनिवेदना शक्ति तन्मयता शक्ति परमविरहा शक्तिरूपा एकधाप्येकादशधा भवति इत्येवं वदन्ति जनजल्पनिर्भयाः एकमताः कुमारव्याससुखशाण्डिल्य गर्गविष्णुकौण्डिन्य शेषोद्वारुणि बलिहनुमद्विभीषणादयोः भक्त्याचार्याः य इदं नारदप्रोक्तं शिवानुशासनं विश्वसिति श्रद्धते स भक्तिमान् भवति